श्रीमन्नारायणीयम् अथ दशमस्कन्दः एकोनचत्वारिंशदशकम् श्रीकृष्णजन्मोत्सवम् योगमायानयनवर्णनम् भवन्तमयमुद्वान् यदुकुलो बहो निःसरन् ददश दे गगनोज्जलजलभरा कलिं दात्मजाम् अहो सलिलसनुचयः स जालोदितो जलौघैव तत्क्षणात् प्रपदमेयता मायौ प्रसुप्तपशुपालिकान् निवृतमारुदत्पालिकाम् अपारुतकवाटिकां का पशुपवाटिकामाविशन् भवन्तमयमर्पयन् प्रसवकल्पके तत्पदाद् वहन् कपटकन्यकां स्वपुरमागतो वेगतः ततस्त्वदनुजारव क्षपितनेत्रवेगद्रव भटोत्करनिवेदित प्रसववार्तयैवार्तिमान् वार्तिमान्, विमुक्तचिकुरोत्कर, त्वरितमापतं भोजराट् अतुष्टैव दृष्टवान् भगिनिकाकरे कन्यकाम् ध्रुवन् कपटशालिनो मधुहरस्य माया भवेत् असाविति किशोरिकां भगिनिका करालिन् गीतां द्विपो इव मृणालि कामाक्षिपन् अयं त्वदनुजामजाम् उपलपट्टके पृष्टवान् ततो भवदुपासको झटिति मृत्युपाशादिव प्रमुच्यतरसैव सा समधिरूढरूपान्तरा अधस्थलमजग्मुषी विकसदष्टबाहुस्फुरन् महायुधमहोगता किल विहाय साद्युते श्रीमात्रे नमः नाम सङ्कीर्तनं गोविन्द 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 नृषसतरखंस ते किमु मया विस्पिष्टया बभूव भवदन्तकवचनचिन्त्यतां ते इति त्वदनुजा विभो कलमुदीर्य तञ्जग्मुषी मरुत्कणपणायिता भुवि च मन्दिराणेयुषी श्रीकृष्णशरणं मम सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द गोविन्द, गोविन्द। प्रगे पुनरगात्मजा वचनमीरिता भूभुजा प्रलम्बकपूतना प्रमुखदान मानिनः भवन् जगति बभ्रमुर्निर्पया कुमारकविमारका किमिव दुष्करन् निष्कृपैः तत पशुपमन्दिरे त्वयि मुकुन्द नन्दप्रिया प्रसूतिशयनेशये रुदति किञ्चिदञ्चपदे विभुज्यवनिता जनैस्तनयसम्भवे घोषिते मुदा किमु वदाम्यो सकलमाकुलं गोकुलम् अहो कलु यशोदय नवकलाय चेतो हरं भवन्तमलमन्तिके प्रथममापि बन्त्या दृशा पुनस्तनभरं निजं सपदिपाय यन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तो जिता भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किं नारदा तथैव पशुपालका किमु न मङ्गलं ते जगत्रितय त्वमिह पा श्रीकृष्णशरणं मम सर्वत्र गोविन्दनामसङ्कीर्तनं गो